तस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयङ्गामस्वं पुरुषानहम् अश्वपूर्वां प्रथमद्याम् अस्विनाथप्रबोधिनीम् श्रियं देवीमुपक्वये श्रीर्मा देवीर्जुषताम् तां स्वस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो भक्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमान् देवसः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि रात्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्तिभासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभोधिमसमर्जं च सर्वाण्यण्डत मे गृहात् गन्धद्वारान्तरादरिषान् नित्यभट्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामिहो भक्वये श्रियम् मनसः काममागोतिं वाचः सत्यमसीमहे वसूनां रूपमन्नः समयश्रेष्ठयतां यशः गर्दमेन प्रजा भूता मयि सम्भव गर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तस्निग्धानि चिक्लेतवस मे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यक्करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्।